स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य अष्टमकक्षायाः भारतजनताहम् इति पाठं पठामः। भारतजनताहम् अभिमानधना विनयोपेता शालीना भारतजनताहम् कुलशादपि कठिना कुसुमादपि सुकुमारा भारतजनताहम् निवसामि समस्ते संसारे मन्ये च कुटुम्बं वसुन्धरां प्रेयः श्रेयः च चिनोम्युभयं सुविवेका भारतजनताहं विज्ञानधनाहं ज्ञानधना साहित्यकला संगीतपरा अध्यात्मसुधा तटिनी स्नानैः परिपूता भारतजनताहं मम गीतैर्मुग्धं समं जगत् मम नृत्यैर्मुग्धं समं जगत् मम काव्यैर्मुग्धं समं जगत् रसभरिता भारतजनताहम् उत्सवप्रियाहं श्रमप्रिया पदयात्रा देशाटनप्रिया लोकक्रीडासक्ता वर्धे अतिथिदेवा भारतजनताहम् मैत्री में सहजा प्रकृतिरस्ति नो दुर्बलतायाः पर्यायः मित्रस्य चक्षुषा संसारं पश्यन्ति भारतजनताः विश्वस्मिन् जगति गताहमस्मि विश्वस्मिन् जगति सदा दृश्ये विश्वस्मिन् जगति करोमि कर्म कर्मण्या भारतजनताहम्. We have thoroughly studied this poem and today we will discuss about the exercises of this lesson. पाठे दत्तानां पद्यानां सस्वरवाचनं कुरुता. प्रश्नानाम् उत्तराणि एकपदेन लिखता. अहं वसुन्धरां किं मन्ये. उत्तरं कुटुम्बं. मम सहजा प्रकृतिः का अस्ति. मम सहजा प्रकृतिः का अस्ति. उत्तरं मैत्री. अहं कस्मात् कठिनं भारतजनताहं. कस्मात् कठिनं. कुलिशात्. कुलिशं नाम वज्रम् अस्ति. अहं मित्रस्य चक्षुषा किं पश्यन्ति भारतजनताहम्. उत्तरं संसारं. संसारं पश्यन्ति. प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखता. भारतजनताहं कैः परिपूता अस्ति. भारतजनताहं कैः परिपूता अस्ति. पश्यामः. परिपूताहं पश्यन्तु. अध्यात्मसुधा तटिनी स्नानैः परिपूताहम्. अत्र पश्यन्तु भवन्तः. अध्यात्मसुधा तटिनी स्नानैः परिपूताहम् इति अस्ति. समं जगत् कथं मुग्धमस्ति. समं जगत् गीतेन मुग्धमस्ति नृत्येन मुग्धमस्ति खलु. समं जगत् मुग्धमस्ति. अत्र पश्यामः. गीतैः मुग्धं नृत्यैः मुग्धं काव्यैः मुग्धम् अस्ति. समं जगत् गीतैः नृत्यैः काव्यैः मुग्धम् अस्ति. अहं किं किं चिनोमि. अहं भारतजनता किं किं चिनोति. चिनोम्युभयं. किम् उभयं. श्रेयश्च प्रेयश्च. अहं प्रेयः श्रेयः च चिनोमि. किं किं चिनोमि. प्रेयः श्रेयः च चिनोमि. अहं कुत्र कदा दृश्ये. अहं सदा विश्वे दृश्ये. विश्वे सर्वत्र सदा दृश्ये. समं जगत् कैः कैः मुग्धम्. समं जगत् कैः कैः मुग्धं. नृत्यैः गीतैः काव्यैः मुग्धम् अस्ति. कथं मुग्धमस्ति. समं मुग्धमस्ति. अवगतम्. अनन्तराभ्यासः. सन्धिविच्छेदं पूरयत. विनयोपेत. विनय अधिकम् उपेत. विनयोपेत गुणसन्धिः. कुसुमादपि. कुसुमात् अधिकम् अपि. कुसुमादपि व्यञ्जनसन्धिः. वर्गस्य प्रथमवर्णस्य स्थाने तृतीयवर्णस्य आगमः. चिनोम्युभयं. चिनोमि अधिकम्
उभयं चिनोम्युभयं यण् सन्धिः नृत्यैर्मुग्धं नृत्यैः अधिकं मुग्धं विसर्गसन्धिः अस्ति विसर्ग इस् बिकमिंग रेफा प्रकृतिरस्ति अत्रापि प्रकृतिः अधिकम् अस्ति प्रकृतिरस्ति विसर्ग इस् बिकमिंग रेफा लोकक्रीडासक्ता लोकक्रीडा अधिकम् आसक्ता लोकक्रीडासक्ता सवर्णदीर्घ सन्धिः विशेषण विशेष्य पदानि मेलयत भवन्तः जानन्ति एव विशेष्यं यस्मिन् लिङ्गे यस्मिन् वचने यस्यां विभक्तौ भवति विशेषणम् अपि तस्मिन् लिङ्गे तस्मिन् वचने तस्यां विभक्तौ भवति अर्थात् पश्यामः सुकुमारा इति स्त्रीलिङ्गे अस्ति अत्र सुकुमारा भारतजनता सुकुमारा भारतजनता इति स्त्रीलिङ्गे अस्ति सहजा स्त्रीलिङ्गे अस्ति प्रकृतिः सहजा प्रकृतिः विश्वस्मिन् सप्तमी विभक्तिः संसारे विश्वस्मिन् संसारे समं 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 जगत् समम् इति नपुंसकलिङ्गे जगत् समस्ते समस्ते जगति समस्ते संसारे विश्वस्मिन् विश्वस्मिन् संसारे इति जगति विश्वस्मिन् जगति इति उभयत्रापि युज्यते भवन्तः पश्यन्तु सुकुमारा भारतजनता सहजा प्रकृतिः विश्वस्मिन् संसारे समं समं जगत् समस्ते जगति इति भवति अनन्तर अभ्यासः अस्ति षष्ठः अभ्यासः समानार्थकपदानि मेलयत अत्रापि समानार्थकपदानि जगति सप्तमी अस्ति संसारे समानार्थकं कुलिशात् वज्रात् प्रकृतिः प्रकृतिः नाम स्वभावः चक्षुषा चक्षुषा नेत्रेण तठिनी नदी तठिनी नाम नदी वसुन्धरां पृथ्वीम् इति भवति उचितकथनानां समक्षम् आम् अनुचितकथनानां समक्षं न इति लिखताम् if the statements given are right say yes with am if they are wrong say no with na अहं परिवारस्य चक्षुषा संसारं पश्यामि न कस्य चक्षुषा मित्रस्य चक्षुषा समं जगत् मम काव्यैः मुग्धमस्ति आम् अहम् अविवेका भारतजनता अस्मि किमिदं शुद्धं न अहं वसुन्धरां कुटुम्बं न मन्ये न अहं वसुन्धरां कुटुम्बं मन्ये अहं विज्ञानधना ज्ञानधना चास्मि अहं विज्ञानधना ज्ञानधना चास्मि आम् सत्यम् एकम् एवम् एतस्य भारतजनताहम् इति पाठस्य अभ्यासः सम्पादितः अस्ति पुनरेकवारं वयं सस्वरं भारतजनताहम् इति कवितां गायामः पश्यन्तु अभिमानधना विनयोपेता शालीना भारतजनताहम् भारतजनताहम् कुलिशादपि कठिना कुसुमादपि सुकुमारा भारतजनताहम् भारतजनताहम् निवसामि समस्ते संसारे मन्ये च कुटुम्बं वसुन्धरां प्रेयः श्रेयः चिनोम्युभयं सुविवेका भारतजनताहम् भारतजनताहम्
विज्ञानधनाहं ज्ञानधन साहित्यकला सङ्गीतपर अध्यात्मसुधातटिनी स्नाने परिपूता भारतजनताहम् भारतजनताहम् मम गीतैर्मुग्धं समं जगत् मम नृत्यैर्मुग्धं समं जगत् मम काव्यैर्मुग्धं समं जगत् रसभरिता भारतजनताहम् भारतजनताहम् उत्सवप्रियाहं श्रमप्रिय पदयात्रादेशाटनप्रिय लोकक्रीडासक्तावर्धि अतिथिदेवा भारतजनताहम् भारतजनताहम् मैत्री मे सहज प्रकृतिरस्ति नो दुर्बलतायाः पर्याय मित्रस्य चक्षुषा संसारं पश्यन्ति भारतजनताहम् भारतजनताहम् विश्वस्मिन् जगति गताहमस्मि विश्वस्मिन् जगति सदा दृश्ये विश्वस्मिन् जगति करोमि कर्म कर्मण्या भारतजनताहम् भारतजनताहम् एतत् अस्माकं सौभाग्यमस्ति यत् वयं भारतदेशे जन्म प्राप्तवन्तः इति देशस्य विषये गौरवं सम्पादयामः सर्वदा अस्माकं गौरवं च प्रकटयामः भवतु शुभदिनं भवतु अनुदिनम् एतेन प्रायः सर्वेपि पाठाः सम्पूर्णतया सम्पन्नाः वर्तन्ते श्रद्धया पठन्तु यदा भवन्तः आगमिष्यन्ति तदा पाठानाम् अभ्यासं सम्यक् लिखित्वा शुद्धतया लिखित्वा समागच्छन्तु भवतु शुभदिनं भवतु अनुदिनं धन्यवादाः ಯಾವುದು